पौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजात गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं ततः किं क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं न भोगेन योगेन वा बाजीराजौ न कान्तामुखेनैव वित्तेषु चित्तं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं ततः किं अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्गे गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च हेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नं गुरोरुक्तवाक्ये मनो यस्य लग्नं।